श्रीकालिकाशतनामावलिः। श्री सदाशिव उवाच। शृणु देवे जगद्वन्द्ये स्तोत्रमेतदमुत्तमं पठनाच्छ्रवणाद्यस्य सर्वसिद्धेश्वरो भवेत्। असौभाग्यप्रशमनं सुखसम्पद्विवर्धनम् अकालमृत्युहरणं सर्वापद्विनिवारणं। श्रीमदाद्याकालिकायाः सुखसन्निध्यकारणं स्तवस्यस्य प्रसीदेन त्रिपुरारिरहं प्रिये। स्तोत्रस्यस्य ऋषिर्देवे सदाशिवौ दादृता छन्दोऽनुष्टुप्देवताद्या कालिका परिकीर्तिता। धर्मकामार्थमोक्षेषु विनियोगः प्रकीर्तितः। अथ शतनाम स्तोत्रम्। ॐ अस्य ककारकूटघटितं श्री आद्याकालिका शतनाम स्तोत्रमन्त्रस्य श्री सदाशिव ऋषेः अनुष्टुप् छन्दः श्री आद्याकालिका देवता धर्म कामार्थमोक्ष सिद्ध्यर्थे जपे विनियोगः। अथ शतनामावलिः। श्री काल्यै नमः। श्री कराल्यै नमः। श्री कल्याण्यै नमः। श्री कलावत्यै नमः। श्री कमलायै नमः। श्री कलिदर्पघ्न्यै नमः। श्री कपरदेश कृपान्वितायै नमः। श्री कालिकायै नमः। श्री कालमात्रे नमः। श्री कालानलसमद्युतये नमः। श्री कपरदिन्यै नमः। श्री करालास्यायै नमः। श्री करुणामृतसागरायै नमः। श्री कृपामय्यै नमः। श्री कृपाधारायै नमः। श्री कृपापारायै नमः। श्री कृपागमायै नमः। श्री कृशानवे नमः। श्री कपिलायै नमः। श्री कृष्णायै नमः। श्री कृष्णानन्दविवर्धिन्यै नमः। श्री कालरात्र्यै नमः। श्री कामरूपायै नमः। श्री कामशापविमोचन्यै नमः। श्री कादम्बिन्यै नमः। श्री कलाधारायै नमः। श्री कलिकल्मषनाशिन्यै नमः। श्री कुमारी पूजन प्रीतायै नमः। श्री कुमारी पूजकालयायै नमः। श्री कुमारी भोजनानन्दायै नमः। श्री कुमारी रूपधारिण्यै नमः। श्री कदम्बवनसञ्चारायै नमः। श्री कदम्बवनवासिन्यै नमः। श्री कदम्बपुष्पसन्तोषायै नमः। श्री कदम्बपुष्पमालिन्यै नमः। श्री किशोर्यै नमः। श्री कलकण्ठायै नमः। श्री कलनादनिनादिन्यै नमः। श्री कादम्बरी पानरतायै नमः। श्री कादम्बरी प्रियायै नमः। श्री कपालपात्रनिरतायै नमः। श्री कङ्कालमाल्यधारिण्यै नमः। श्री कमलासनसन्तुष्टायै नमः। श्री कमलासनवासिन्यै नमः। श्री कमलालयमध्यस्थायै नमः। श्री कमलामोदमोदिन्यै नमः। श्री कलामोदविलासिन्यै कलहंसगत्यै नमः। श्री कलैव्यनाशिन्यै नमः। श्री कामरूपिण्यै नमः। श्री कामरूपकृताभासायै नमः। श्री कामपीठविलासिन्यै नमः। श्री कमनीयायै नमः। श्री कल्पलतायै नमः। श्री कमनीय विभूषणायै नमः। श्री कमनीय गुणाराध्यायै नमः। श्री कोमलांग्यै नमः। श्री कृशोदर्यै नमः। श्री कर्णामृत संतोषायै नमः। श्री कारणानंद सिद्धिदायै नमः। श्री कारणानंद जापेष्टायै नमः। श्री कारणार्चन हर्षितायै नमः। श्री कारणार्णव सम्मग्नायै नमः। श्री कारणव्रतपालिन्यै नमः। श्री कस्तूरी सौरभामोदायै नमः। श्री कस्तूरी तिलकोज्ज्वलायै नमः। श्री कस्तूरी पूजनरतायै नमः। श्री कस्तूरी पूजक प्रियायै नमः। श्री कस्तूरी दाहजनन्यै नमः। श्री कस्तूरी मृगतोषिण्यै नमः। श्री कस्तूरी भोजन प्रीतायै नमः। श्री कर्पूरामोदमोदितायै नमः। श्री कर्पूरचन्दनोक्षितायै नमः। श्री कर्पूरमालाभरणायै नमः। श्री कर्पूरकारणाह्लादायै नमः। श्री कर्पूरामृतपायिन्यै नमः। श्री कर्पूरसागरस्नातायै नमः। श्री कर्पूरसागरालयायै नमः। श्री कूर्चबीजजपप्रीतायै नमः। श्री कूर्चजापपरायणायै नमः। श्री कुलीनायै नमः। श्री कौलिकाराध्यायै नमः। श्री कौलिकप्रियकारिण्यै नमः। श्री कुलाचारायै नमः। श्री कौतुकिन्यै नमः। श्री कुलमार्गप्रदर्शिन्यै नमः। श्री काशीश्वर्यै नमः। श्री कष्टहर्त्र्यै नमः। श्री काशीशवरदायिन्यै नमः। श्री काशीश्वरी कृतामोदायै नमः। श्री काशीश्वर मनोरमायै नमः। श्री कलमञ्जीरचरणायै नमः। श्री क्वणत्काञ्ची विभूषणायै नमः। श्री काञ्चनाद्रिकृताधारायै नमः। श्री काञ्चनाञ्चलकौमुद्यै नमः। श्री कामबीजजपानन्दायै नमः। श्री कामबीजस्वरूपिण्यै नमः। श्री कुमतिज्ञै नमः। श्री कुलीनार्तिनाशिन्यै नमः। श्री कुलकामिन्यै नमः। श्री क्रीं ह्रीं श्रीं मन्त्रवर्णेन कालकर्टकघातिन्यै नमः। इति महानिर्वाणतन्त्रे सप्तमोलास्सान्तर्गता श्रीककारकूटघटितम् आद्या वा कालिका शतनामावली सम्पूर्णा।